नानाभक्षसमन्वितं तदक्षीरकृतोपेतं नैवेद्यं समर्पयामि। ओं भूर्भुवस्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ऋतं त्वा सत्येन परिषञ्चामि। पदार्थाలను ముట్టుకోండి చేతోటి। అమృతమస్తు అమృతోపస్తరమణసే। ఓం ప్రాణాయ స్వాహా ఓం వ్యానాయ స్వాహా ఓం ఉదానాయ స్వాహా ఓం అపానాయ స్వాహా ఓం సమానాయ స్వాహా ఓం బ్రహ్మణే నమః। मध्ये मध्ये पाणिं समर्पयामि। हस्तो प्रक्षालयामि मालो प्रक्षालयामि शुद्धात्मन्यं समर्पयामि उत्तरापोषं समर्पयामि नमस्करोमि। ताम्बूलं समर्पयामि दक्षिणां समर्पयामि नक्षत्रान् समर्पयामि पुष्पै पूजयामि नमस्करोमि। देवताभ्यो नमः। अथ धूपं
कर्पूरमण्डलं दर्शयामि ओम अघोरेभ्यो नघोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वसर्वेभ्यो नमस्ते अस्तु रुद्रं करुणावतारं संसारसारं भुजगेन्द्रहारं पादावसन्तं हृदयारविन्दे भावं भवामि सैतं नमामि हस्तैकुरङ्गं गिरिमकरन्दं शृङ्गारिताङ्गं गिरिजानुसङ्गं मूकेन्द्रसङ्गं मदनगवन्दं श्रीशैललिङ्गं शिरसा नमामि कर्पूरगौरं करुणावतारं साम्राज्यं भोज्यं स्वराज्यं वैराज्यं परमेष्टं राज्यं महाराज्यमाधिपत्यमयं श्रीअन्नपूर्णादेवी नमो नमः महामंगलराज कर्पूरराजं दर्शयामि नमस्करोमि जय बोलो अन्नपूर्ण माता